वाचस्पते प्रतियानि अस्मन्दिपोपेशं चतुष्पदे स्वाहा। इदं वास्तुपुरुषाय ॐ त्र्यम्बकाय नमः शिवाय महारुद्राय वराकुफुर्या वैद्यनाथाय स्वाहा। ॐ त्र्यम्बकाय नमः शिवाय महारुद्राय बाबा चन्दनेश्वरनाथाय स्वाहा। ॐ क्लीं क्लीं कालिकायै स्वाहा। ॐ लक्ष्मीनारायणाय स्वाहा। ॐ चैतन्यदेवाय स्वाहा। ॐ अभिरामनाथाय स्वाहा। ॐ जगन्नाथाय स्वाहा। बलभद्राय स्वाहा। सुभद्राय स्वाहा। ॐ यजमानाय पूर्णकामाय स्वाहा। अश्विनी स्वाहा। कुमाराय स्वाहा। अश्विनी स्वाहा। कुमाराय स्वाहा। ॐ ॐ खरवं स्थूलतनो गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रसन्नवदनं दारुणगन्धस्थलं दन्ताघातवितरितागिरिवरि सिन्दूरः सुमहाकरं वन्दे सुरसुतासुतगणपति श्रीप्रभुं कामदं भुवनसाय त्वचनारविन्दे भक्तिपुष्पाञ्जलि समर्पयामि। समर्पणमस्तु। ॐ कर्पूरगौरं करुणावतारो संसारसारो भुजगेन्द्रहार सदा वसन्ता हृदयारविन्दे भवन् भवानी सहितं नमामि। ॐ विष्णुवे नमो नारायणाय त्वचनारविन्दे भक्तिपुष्पाञ्जलि समर्पयामि। समर्पणमस्तु। ॐ मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरि यत्पूजितमया देवी परिपूर्णं तदोऽस्तु मे। आवाहनं न जानामि न जानामि तवार्चन तव पूजां जानामि क्षमस्व परमेश्वरी माल। ॐ कालिकादेवी त्वचनारविन्दे भक्तिपुष्पाञ्जलि समर्पयामि। समर्पणमस्तु। पुस्तकाड ज्वार। ॐ शोपकरणमस्तु शोपकरणमस्तु। ॐ जातव्या पयोसा शम्भुहृद्यान्तरैक्यादपादहृद्या हिरण्यस्थानस्वा सर्वसंज्ञा स्वा भवन्तु। ॐ प्रणायो पञ्चाहुति। ॐ दानाय स्वाहा स्मराय स्वाहा स्वाहा। ॐ ततुराळगाय रतं ग्रादिभूषं सदा तदुर्गस्याधूम्। ॐ गच्छं गच्छं सुरश्रेष्ठ स्वस्थानं परम ब्रह्मस्तत्र ब्रह्मादयं देवस्तत्र उच्छोतास समुद्र गच्छ स्वाहा। घटनावाग्नि गच्छ स्वाहा। स्वस्थान गच्छ। କିସ ଭୋଜି କି ଭୁଜିଅ ନା କିସ ନା କିସ କହୁଛୁ ସେ ବନା ଏକାଥରେ ଦେଇଦେବୁ ଗୋଟେ ଥାଳି ସଜ କରିଦିଅ ସେଠି। ସେଠୁ ଆଉ ସାରିନେ ନା? ନା ନା, ଏଇଠି ସଜ କରିଦିଅ, ମୁଁ ନେଇକି ଏକାଥରେ ପଳେଇବି। ଯଶୋଦାକୁ କହିଦେବି ସନ୍ଧ୍ୟା ବେଳକୁ ନହେଲେ କରିବା। ଖସେ ଖସେ ତ୍ରିୟାଉସଂ ଜମଦଗ୍ନି ତ୍ରିୟାଉସଂ ଏଇଠିକି ଯିବ। ଯଦ୍ଦେବାନା ତ୍ରିୟାଉସଂ ତନ୍ମେସ୍ତୁ ତ୍ରିୟାଉସଂ ଧ स्वस्तिर पुण्याहं पुण्याहं वस्तु विज्ञापयाम सदंगो ब्रह्मणेभ्यो राज्ञ प्रजानं सन्तिर्भवन्तु। अस्य भरद्वाजस पुत्र दिव्य प्रकाश नाम ध्येयस्य अद्य दिने काली पूजा समय संकल्प महंग मच्छेद्र मच्छेद्रमस्तु। कुशकार स्वस्तिर पुण्याहं पुण्याहं वस्तु विज्ञापयाम सदंगो ब्रह्मणेभ्यो राज्ञ प्रजानं सन्तिर्भवन्तु। अस्य षण्ढल्य पुत्र रामकृष्ण देव शर्माहं मम यजमानस्य भरद्वाजस पुत्र दिव्य प्रकाश नाम ध्येयस्य अद्य दिने गण साधि पंचदेवता पूजा काली पूजा कर्म कर्मदमच्छेद्रमस्तु। ॐ जन्तु देव गुणा सर्वे पूजमादाय सागराजमान हितारसाय पुनरागमनास्य स्वस्थान गच्छ। ये जुहार ही पड़ो। ଘରୁ ଦେଇକି ତମେ ଛୁଟିରେ ଯିବ। ଘରକୁ।